इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः रूपलाल शर्मा। आदौ मुख्यवार्ताः। प्रधानमंत्री श्री नरेन्द्र मोदी अकथयत् यत् कृषकाः राष्ट्रनिर्माणे सशक्त सहभागिनः सन्ति, तेषां प्रयासैः च आत्मनिर्भर भारताभियानं सशक्तं भवति। रक्षामन्त्री राजनाथ सिंहः अवदत् यत् पूर्वसैनिकाः राष्ट्रिय चैतन्यस्य जीवन्तस्तम्भाः, सामूहिक साहसस्य च प्रतीकत्वेन वर्तन्ते। भारतदेशेन ईरानदेशे स्थिताः स्वीयाः नागरिकाः संसूचिताः यत् ते वाणिज्यिक विमानानाम् अन्येषां च उपलब्ध परिवहन संसाधनानाम् उपयोगं कृत्वा यथा कथञ्चित् ईरानदेशं परित्यजेयुः। थाईलैण्ड देशे अद्य प्रातः गच्छति रेलयाने निर्माणकार्ये संलग्नस्य क्रेन इत्यस्य पतनेन 29 जनाः मृताः, 65 जनाश्च व्रणिताः। अपि च क्रीडावार्तायां भारत न्यूजीलैण्ड दलयोर्मध्ये जायमानायाः एकदिवसीय क्रिकेट प्रतिस्पर्धा मालिकायाः द्वितीया स्पर्धा अद्य राजकोटस्य निरञ्जन शाह क्रीडाङ्गणे सञ्जायते। अथ वार्ताः विस्तरेण। प्रधानमन्त्री श्री नरेन्द्र मोदी अकथयत् यत् कृषकाः राष्ट्रनिर्माणे सशक्त सहभागिनः सन्ति, तेषां प्रयासैः च आत्मनिर्भर भारताभियानं सशक्तं भवति। श्री मोदी उक्तवान् यत् केन्द्र सर्वकारः कृषकाणां सशक्तीकरणाय प्रतिबद्धो वर्तते, अथ च एतदर्थम् अजस्रं प्रयासं कुरुते। श्री मोदी अद्य सूचना प्रसारण राज्यमन्त्रिणः डॉक्टर एल मुरुगनस्य आवासे आयोजिते पोंगल समारोहे अकथयत् यत् पोंगल पर्व जीवन्त तमिल संस्कृतेः प्रकृत्या सह च तस्य युक्ततायाः उत्सवः अस्ति। प्रधानमन्त्री मोदी अकथयत् यत् पोंगल उत्सवः प्रकृत्या परिवारेण समाजेन च सह सन्तुलन स्थापनस्य मार्गं प्रशस्तीकरोति। श्री मोदी अकथयत् यत् पोंगल इति पर्व सम्प्रति वैश्विक पर्वत्वेन सञ्जातम्, अथ च इदं कृषकैः कृतस्य श्रमस्य सम्माननं संसूचयति। श्री मोदी उक्तवान् यत् इदं पर्व पृथिवीं सूर्यं च प्रति कृतज्ञताभिव्यक्तेः अवसरः अस्ति। सम्प्रति देशस्य अन्येषु क्षेत्रेषु विद्यमानाः जनाः अपि लोढी, मकरसंक्रान्ति, माघबिहु, पोंगल सदृशानाम् उत्सवानां हर्षोल्लासे निमग्नाः दृश्यन्ते। एते उत्सवाः एकं भारतं श्रेष्ठं भारतम् इत्यस्य भावनां दृढीकुर्वन्ति। इस समय देश के अलग अलग हिस्सों में लोहड़ी, मकर संक्रांति, माघ बिहू और अन्य त्योहारों की भी उमंग है। मैं भारत और दुनिया भर में रहने वाले सभी तमिल भाई बहनों को पोंगल की और सभी पर्वों की बहुत बहुत शुभकामनाएं देता हूं। प्रधानमन्त्री श्री नरेन्द्र मोदी इदमपि कथितवान् यत् पोंगलोत्सवः जनान् प्रेरयति, निर्दिशति च यत् जनाः प्रकृतिं प्रति कृतज्ञभावं सदैव जीवनशैल्यामेव सम्मेलयेयुः। श्री मोदी उक्तवान् यत् प्राकृतिक संसाधनानां संरक्षणदायित्वं जनतायाः दायित्वमस्ति। प्रधानमन्त्रिणा इदमपि कथितं यत् भविष्यति काले मृदायाः गुणवत्ता सुरक्षिता स्यात्, अपि च जल संरक्षणस्य संसाधनानां च समुचित उपयोगः स्यादिति वर्तमानकालिकी आवश्यकता वर्तते। श्री मोदिना कथितं यत् मिशन लाइफ इत्यस्य अन्तर्गतम् एकः वृक्षः मातुः नाम्नः स्यात्, अथ च अमृत सरोवरः इत्येतादृशाः उपक्रमाः ऐक्यभावनां वर्धयन्ति। प्रधानमन्त्री श्री मोदी अवदत् यत् तमिल संस्कृतिः समग्रे देशे मानवतायाः सामूहिक न्यासत्वेन वर्तते। तमिल संस्कृतौ कृषकाः जीवनस्य आधारत्वेन मन्यन्ते। तमिल संस्कृतिः विश्वस्य प्राचीनतम सभ्यतासु संस्कृतिषु च अग्रगण्या वर्तते, अपि च इयं संस्कृतिः नैकाः शताब्दीः परस्परं संयोजयति, इतिहासात् शिक्षते, अथ च वर्तमानं भविष्यत्कालं प्रति नयति। श्री मोदिना इदमपि कथितं यत् तमिल संस्कृतेः प्रेरितं भूत्वा भारतं स्ववंशानुक्रमेण रिक्तेन च शक्तिं प्राप्नोति, अपि च नवीनाः संभावनाः प्रति अपि प्रशस्ति करोति। हमारे तमिल जीवन में पोंगल एक सुखद अनुभूति की तरह है। इसमें अन्नदाता की मेहनत, धरती और सूर्य के प्रति आभार का भाव है। साथ ही ये पर्व हमें प्रकृति, परिवार और समाज में संतुलन बनाने का रास्ता दिखाता है। प्रधानमन्त्री श्री नरेन्द्र मोदी मकर संक्रान्तेः, उत्तरायणस्य, माघबिहु इत्यस्य च अवसरे देशवासिभ्यः हार्दिक्यः शुभकामनाः प्रदत्तवान्। सञ्चारतन्त्रमाध्यमेन प्रदत्ते सन्देशे प्रधानमन्त्रिणा आशा अभिव्यक्ता यत् मकर संक्रान्तेः अयं पवित्रोत्सवः सर्वेषां जीवनं सुख शान्ति स्वास्थ्य समृद्धिपूर्णं च करिष्यति। श्री मोदिना कथितं यत् माघबिहु इति उत्सवः
नवसस्यस्य समृद्धे ऐक्यस्य च उत्सवः अस्ति। प्रधानमन्त्री अकामयत् यत् कृतज्ञतायाः सद्भावस्य च भावनया देशः निरन्तरं समुज्ज्वलः समृद्धियुक्तश्च भविष्यति। आदेशमद्य मकरसंक्रान्तेः पर्व सोल्लासं सोत्साहं च आमान्यते। मकरसंक्रान्तिः शैत्यकालस्य समाप्तेः दीर्घदिनानां च आरम्भस्य प्रतीकत्वेन वर्तते। देशस्य विभिन्न भागेषु अयम् उत्सवः पृथक् पृथक् नामभिः समुदीर्यते। तत्र हि तमिलनाडु मध्ये अयम् उत्सवः पोंगल इति नाम्ना, गुजरात प्रान्ते उत्तरायणम्, असम राज्ये च भोगाली बिहु, पश्चिम बंग प्रान्ते च अयं हि उत्सवः पौष संक्रान्ति इति नाम्ना ख्यायते। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। रक्षामन्त्री राजनाथ सिंह वदति यत् पूर्वसैनिकाः राष्ट्रिय चैतन्यस्य जीवन्तस्तम्भाः, सामूहिक साहसस्य च प्रतीकाः, आगामि वंशानुक्रमस्य च कृते प्रेरणास्रोतभूताः सन्ति। सशस्त्रबल पूर्वसैनिक दिवस अवसरे अद्य नवदेहल्यां श्रीसिंहः अवदत् यत् पूर्वसैनिकाः राष्ट्रनिर्माणस्य च प्रत्येकम् अवसरे योगदानं यच्छन्ति। अनेन सहैव अनुशासन नेतृत्व साहस सदृशैः गुणैः समाजस्य मार्गदर्शनं कुर्वन्ति। रक्षामन्त्रिणा इदमपि कथितं यत् पूर्वसैनिकानां गणवेशस्य वर्णः कार्यस्थलं च कामं परिवर्तेत। पुनरपि तेषु देशभक्तिः, सेवाभावना च सदैव तथैव पूर्ववदेव च तिष्ठति। साथियों, आप सभी केवल सर्विस से रिटायर हुए एक सैनिक मात्र नहीं हैं। आप हमारी राष्ट्रीय चेतना की जीवंत स्तंभ हैं। आप हमारे सामूहिक साहस के प्रतीक और हमारी भावी पीढ़ियों के आप प्रेरणा स्रोत हैं। 20 साल की उम्र के आसपास जब आप लोगों ने यह निर्णय लिया होगा कि आपको आर्म्ड फोर्सेज में जाना है, तो आपने उस समय केवल एक पेशा नहीं चुना था, एक सैनिक के रूप में आपने एक संकल्प लिया था, जहां व्यक्ति स्वयं को पूर्णतः राष्ट्र के लिए समर्पित कर देता है। श्रीसिंहः पूर्वसैनिकान् साग्रहं निवेदितवान् यत् ते स्वीयानुभवानां माध्यमेन युवजनानां मार्गदर्शनं कुर्युः, अपि च अग्निवीरेभ्यः युवसैनिकेभ्यश्च समुचित दिशाः प्रदद्युः। अन्ते च रक्षामन्त्री पूर्वसैनिकान् उद्दिश्य इदमपि अकथयत् यत् आवश्यकतायां सत्यां ते आपात परिस्थितौ नागरिक प्रशासन सहयोगार्थं सदैव सन्नद्धाः तिष्ठेयुः इति। भारतदेशेन स्वनागरिकाः संसूचिताः ये च ईरानदेशे तत्र निवसन्ति यत् ते ईरानदेशात् वाणिज्यिक विमानैः अथवा उपलब्धानाम् अन्येषां परिवहन साधनानाम् उपयोगं कृत्वा ईरानदेशं परित्यजेयुः। तेहरान स्थितेन भारतीय दूतावासेन जनानां साहाय्यार्थं दूरभाष संख्या अपि प्रकाशिता अस्ति। सा च इत्थं वर्तते 989128109115 इति। अनया संख्यया ते दूरभाषं कृत्वा साहाय्यं प्राप्तुं शक्नुवन्ति। अथ च दूतावासेन सह cons.twhran@mea.gov.in इति अणुसङ्केतेनापि ते सम्पर्कं कर्तुं शक्नुवन्ति। थाईलैंड देशे अद्य प्रातः सञ्चाल्यमान रेलयाने निर्माणकार्ये संलग्नस्य क्रेन इत्यस्य पतनेन 29 जनाः मृताः, 65 जनाः च व्रणिताः। रेलयानं बैंकॉक नगरात् उत्तरपूर्वी क्षेत्रं प्रति गच्छति स्म। नाखोन राजसीमा प्रान्तस्य सिखियो जनपदे एषा घटना सञ्जाता। दुर्घटनायाः समये नौकायां 95,100 यात्रिणः आसन्। सेना प्रमुखः उपेन्द्र द्विवेदी अद्य प्रोक्तवान् यत् ऑपरेशन सिन्दूरमिति देशस्य संकल्पस्य संयमस्य च किञ्चित् निर्णायकं प्रदर्शनमासीत्, येन च सशस्त्रबलानां नैतिक शक्तेः कुशलोत्कृष्टतायाः च प्रदर्शनम् अभवत्। सेना प्रमुख उपेन्द्र द्विवेदी नवदेहल्यां राष्ट्रिय कैडेट कोर NCC इत्यस्य गणतन्त्र दिवस पद सञ्चलन शिविरं 26,200 सम्बोधयन् तथ्यमिदं समुद्घाटितवान्। भारत न्यूजीलैंड दलयोर्मध्ये एक दिवसीय क्रिकेट श्रृंखलायाः द्वितीय स्पर्धा अद्य राजकोट नगरस्य निरञ्जन शाह क्रीडाङ्गणे क्रीड्यते। भारतीय दलेन आदौ क्रीडता 7 क्रीडकानां हानौ 84,200 धावनाङ्काः समर्जिताः सन्ति। अवधेयं यत् पूर्वमपि 1-0 इत्यतः